इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। सर्वेभ्यः नमस्काराः। अद्य वयं वैशेषिकसूत्रम् ग्रंथम् अवलंब्य किंचित् व्याख्यानं कुर्मः। तत्र वैशेषिकसूत्रम् इति वैशेषिकदर्शनसम्बद्धं भवति। तत्र आदौ किंचित् दर्शनस्य परिचयं किंचित् दास्यामि, ततः परम् एतद् विषये किंचित् पश्यामः। तत्र दर्शनम् इत्युक्तौ दृश्यते अनेन इति दर्शनम्। दृश्यते आत्मा दृश्यते। यतः अस्माकं संसारलक्षण दुःख निवृत्त्यर्थम अथवा संसार लक्षण दुःख निवृत्ति रूप मोक्ष प्राप्त्यर्थम आत्मनः साक्षात्कारः आवश्यकः। तत्र कस्यापि वैमत्यं नास्ति। तर्हि आत्मनः साक्षात्कारः अपेक्षितः। कथम् आत्मनः साक्षात्कारः भवति इति चेत् तत्र वेदार्थज्ञानेन अथवा वेदार्थप्रतिपादक शास्त्रं यदस्ति तादृशशास्त्रश्रवणेन आत्मसाक्षात्कारः भवति। तर्हि दृश्यते आत्मा अनेन शास्त्रश्रवणेन अथवा श्रुतशास्त्रेण भवति इति एतत् शास्त्रं दर्शनम् इति उच्यते। करणे ल्युडन्तः शब्दः भवति दर्शनशब्दः। दर्शनसाधनम्। कथं दर्शनसाधनम्? आत्मसाक्षात्कारः अपेक्षितश्चेत् प्रथमतः आत्मश्रवणम् अपेक्षितम्। आत्मश्रवण मनन निधिध्यासनैः आत्मसाक्षात्कारः भवति। तर्हि आत्मविषयकं श्रवणम् इत्युक्तौ तत् प्रतिपादकम् आत्मप्रतिपादकं शास्त्रम् अपेक्षितम्। अतः परम्परया दर्शनशब्दः शास्त्रपरः भवति। तथा च दर्शनम् इत्युक्तौ शास्त्रमेव। इतर आत्म इतर प्रतिपादकं यत् शास्त्रं तत् दर्शनम् इति उच्यते। तत् लौकिकं शास्त्रम् इति सामान्यतः उच्यते। आत्म प्रतिपादकम् अथवा तत्त्वसाक्षात्कार औपैकं यत् शास्त्रं तदेव शास्त्रं दर्शनम् इति शब्देन उच्यते। इदं च दर्शनम् आस्तिक नास्तिक दर्शन भेदेन द्वादश विधम् इति उच्यते। तत्र आस्तिक दर्शनानि इत्युक्तौ षट् भवन्ति। बौद्ध दर्शनं बौद्धानां चातुर्विध्यम् अस्ति इति कृत्वा चतुर्विधं दर्शनं बौद्ध दर्शनं वर्तते। पुनश्च चार्वाक दर्शनं,
पुनश्च जैनदर्शनम् आहत्य षट् दर्शनानि तत्र नास्तिकदर्शनानि इति उच्यते। आस्तिकदर्शनानि अपि षट् वर्तन्ते। तत्र अतीव प्राचीनदर्शनम् इत्युक्तौ आस्तिकदर्शनम् इत्युक्तौ वैशेषिकदर्शनमेव। वैशेषिकदर्शनं पुनः न्यायदर्शनं पुनः पूर्वमीमांसादर्शनं पुनः उत्तरमीमांसादर्शनं पुनः सांख्यदर्शनं पुनः योगदर्शनम् इति आहत्य षड्विध आस्तिकदर्शनानि सन्ति। तत्र वैशेषिकदर्शनप्रवर्तकाः भवन्ति महर्षयः कणादाः। कणादमहर्षिणा एव इदं शास्त्रं वैशेषिकशास्त्रम् अथवा वैशेषिकसूत्रं प्रणीतम्। तस्यैव कणादस्य उलूकः इति नाम अथवा औलूक्यः इति नाम आसीत्। अतएव कणाददर्शनं वैशेषिकदर्शनमेव औलूक्यदर्शनम् इति नामान्तरेण अपि कीर्त्यते। इदञ्च दर्शनम् अतीव प्राचीनदर्शनम् इति उच्यते। किमर्थमिति वयं पश्यामः। तत्र सांख्यसूत्रं यदस्ति न वयं षट्पदार्थवादिनः वैशेषिकादिवत् इति एकं सूत्रमस्ति सांख्यसूत्रम्। अनेन सूत्रेण अवगम्यते सांख्यदर्शनात् प्रागेव इदं दर्शनम् अस्ति अथवा आसीत् इति अस्माभिः अवगन्तुं शक्यते। पुनः ब्रह्मसूत्रेपि महत् दीर्घवद्वा ह्रस्वपरिमण्डलाभ्याम् इति ब्रह्मसूत्रमस्ति। अनेन सूत्रेणापि अवगन्तुं शक्यते। अनेन सूत्रेण किं प्रतिपाद्यते इत्युक्तौ तत्र वैशेषिकमतं यदस्ति तत् निषिध्यते। तर्हि अनेन अवगम्यते एतस्मादपि प्राक्कालीनं दर्शनम् अस्ति वैशेषिकदर्शनम् इति अवगन्तुं शक्यते। पुनश्च कणादसिद्धान्तः वर्तते शब्द अनित्यत्ववादः। शब्द अनित्यत्वम् इति यदस्ति तद् कणादस्य सिद्धान्तः। तन्निराकरोति जैमिनिः महर्षिः मीमांसासूत्रप्रवर्तकः। अनेनापि अवगन्तुं शक्यते मीमांसा सूत्रात् प्रागेव इदं वैशेषिकदर्शनम् अभवत् इति अस्माभिः अवगन्तुं शक्यते। तर्हि अतीव प्राचीनदर्शनम् इदं वैशेषिकदर्शनम्। कणादमहर्षिणा प्रणीतमिदं दर्शनम्। तत् अयम् इदानीम् अस्मिन् सन्दर्भे वयं पठामः। अत्र पाठनशैली कथं भवेत् इति चेत् सूत्रं पठ्यते, सूत्रार्थः वर्ण्यते, यत्र यत्र आवश्यकमस्ति तत्र सर्वत्रापि अथवा प्रतिसूत्रेपि कदाचित् शङ्करमिश्रविरचित उपस्कारः इति ग्रन्थः अस्ति। तादृशग्रन्थस्य साहाय्यं पुनश्च उत्तमूर् वीरराघवाचार्येण विरचितः कश्चन ग्रन्थः वैशेषिकरसायनम् इति ग्रन्थः अस्ति। तस्यापि ग्रन्थस्य साहाय्यं स्वीक्रियते। अस्माकम् उद्देश्यं प्रायेण सूत्रं
तत्र विद्यमानानां पदानां छेदः पुनश्च तत्र विद्यमानानां पदानाम् अर्थः पुनः भावार्थः पुनः विशेषविचारः इति एवमेव अत्र अस्मिन् सन्दर्भे पाठ्यते। इदानीं तत्र प्रथमं सूत्रमस्ति अथातो धर्मं व्याख्यास्यामः इति कणादमहर्षेः प्रथमं सूत्रमस्ति अथातो धर्मं व्याख्यास्यामः इति। अत्र अस्मिन् सूत्रे अथ अतः धर्मं व्याख्यास्यामः इति चत्वारि पदानि सन्ति। अत्र किं विवक्षितम्? एतत् ग्रन्थः किमर्थम् आरभ्यते? प्रथमसूत्रं किमर्थम् आगतम् इति अस्माकं किञ्चित् अवतरणिका जिज्ञासा वर्तते। तत्र उपस्कारकर्तृभिः शङ्करमिश्रैः एवं प्रतिपाद्यते। तापत्रयपराहता विवेकिनः तापत्रयनिवृत्तिनिदानम् अनुसन्दधानाः नानाश्रुतिस्मृतिइतिहासपुराणेषु आत्मतत्त्वसाक्षात्कारमेव तद् उपायम् आकलयां बभूवुः। तत्प्राप्तिहेतुमपि पन्थानं जिज्ञासमानाः परमकारुणिकं कणादं मुनिम् उपसेदुः। अथ कणादः मुनिः तत्त्वज्ञानवैराग्य ऐश्वर्यसम्पन्नः षण्णां पदार्थानां साधर्म्यवैधर्म्याभ्यां तत्त्वज्ञानमेव आत्मतत्त्वसाक्षात्कारप्राप्तये परमपन्थाः इति मनसि कृत्वा तच्च निवृत्तिलक्षणात् धर्मात् एतेषाम् अनायासेन चेष्यति इति लक्षणतः स्वरूपतश्च धर्ममेव प्रथमम् उपदिशामि अनन्तरं षडपि पदार्थान् उद्देश लक्षण परीक्षाभिः उपदेक्ष्यामि इति हृदि निधाय तेषाम् अवधानाय प्रतिजानीते अथ इति। तापत्रयम् अस्माकं विद्यते। तापः नाम दुःखम्। दुःखत्रयं विद्यते। संसारिणां सर्वेषामपि अवश्यमेव दुःखत्रयं विद्यते। आध्यात्मिकम्, आदिभौतिकम्, आदिदैविकम् इति अवश्यं तापत्रयं भविष्यत्येव। एतत् तापत्रयं कथम् अस्माकं जीवानां न भवेत्, तस्य मार्गः कः इति विवेकिनः चिन्तयन्ति। तैः अन्ततः गत्वा श्रुति स्मृति पुराण इतिहास द्वारा एकः मार्गः अन्ततः अयमेव मार्गः अस्ति, नान्यपन्थाः विद्यते इति तैः चिन्तितं। सः कः मार्गः इति चेत् आत्मनः स्वरूपम् अवगन्तव्यम्, आत्मतत्त्वसाक्षात्कारः अपेक्षितः। आत्मतत्त्वसाक्षात्कारेणैव संसारनिवृत्तिलक्षणरूप संसारनिवृत्तिलक्षणः मोक्षः
प्राप्तुं शक्यते इति तैः विवेकिभिः अयं मार्गः निश्चितः। अयं मार्गः निश्चितः। परन्तु आत्मतत्त्वसाक्षात्कारः मार्गः इति तैः सर्वैः विवेकिभिः अवगतम्। अयं मार्गः अस्ति। परन्तु आत्मतत्त्वसाक्षात्कारः कथं प्राप्तुं शक्यते? तद् प्राप्यते चेदेव खलु अस्माभिः मुक्तिः प्राप्तुं शक्यते। तर्हि आत्मतत्त्वसाक्षात्कारः कथं प्राप्तव्यः? तस्य मार्गः कः इति शिष्याः परमकारुणिकं भगवन्तं कणादम् उपसेदुः। परमकारुणिकः भगवान् कणादः तत्त्वज्ञान वैराग्य ऐश्वर्य संपन्नः आत्मतत्त्वसाक्षात्कारार्थं कः मार्गः उचितः इति तेषां शिष्याणां कृते उपदिष्टवान्। तत्र प्रथमतः धर्मस्वरूपम् उपदिश्य अनन्तरं कः मार्गः अस्ति, कथं भवति इति उपदिश्यते कणादमुनिना। कः मार्गः स्यात् इति चेत् आत्मतत्त्वसाक्षात्कारः अपेक्ष्यते इत्युक्तौ आत्मनः स्वरूपम् अवगन्तव्यम्। आत्मनः स्वरूपम् अवगन्तव्यम् इत्युक्तौ कदा स्पष्टतया अवगन्तुं शक्यते चेत् आत्म इतर पदार्थानां स्वरूपम् अवगन्तव्यम्। तद् अवगत्य तत्स्वरूपभूतः आत्मा न भवति। आत्मनः स्वरूपम् अन्यदेव। आत्मनः यत् स्वरूपम् अस्ति तद् अन्यत्र न भवति इति एवं साधर्म्य वैधर्म्य पुरस्सरम् आत्मनः स्वरूपम् अवगन्तव्यं भवति। तर्हि आत्मनः स्वरूपम् अवगन्तव्यं चेत् अयम् आत्मा आत्म इतर भिन्नः इति एवं ज्ञानम् अपेक्षितम्। एतद् अवगतं चेदेव आत्मनः स्वरूपं स्पष्टम् अवगतम् इत्यर्थः, अन्यथा न भवति। गोः ज्ञानं स्पष्टं ज्ञानम् इत्युक्तौ को अर्थः? अयमेव गौः नान्यः इति ज्ञानम् अपेक्षितम्। अयमेव गौः नान्यः इत्युक्तौ को अर्थः? अयं गौः गवेतर महिषादि भिन्नः इति ज्ञानम्। तर्हि एतादृशं स्पष्टं ज्ञानं यद् भवति तदा एव तद्विषये प्रवर्तकं भविष्यति। तद्वदेव अत्रापि आत्मनः तत्त्वसाक्षात्कारः अपेक्षितः इति चेत् आत्मनः तत्त्वं प्रथमतः श्रोतव्यम्। आत्मनः तत्त्वं मन्तव्यम्। आत्मनः तत्त्वं निदिध्यासनीयम् अस्ति। कथं चेत् आत्मनः तत्त्वं प्रथमतः श्रोतव्यं। तदपि कथं? साधर्म्य वैधर्म्य पुरस्सरम् आत्मनः तत्त्वम् अवगन्तव्यं भवति। तर्हि आत्मा आत्मेतर भिन्नः इति अवगन्तव्यं चेत् आत्म इतरः कः इति आदौ ज्ञातव्यम्। तस्य स्वरूपमपि पुनः स्पष्टतया अवगन्तव्यम्। तदर्थं तत् पदार्थानां निरूपणं तत्र कणादमुनिना कृतम्। ततः प्रागेव
आत्मनः स्वरूपम् अवगन्तव्यं, ततः आत्मनः तत्त्वसाक्षात्कारः भवति। तर्हि आत्मनः तत्त्वसाक्षात्कारः भवति इत्युक्तौ तदेव मोक्षसाधनम्। तथाविध मोक्षसाधनं किम्? आत्मतत्त्वसाक्षात्कारः। सः आत्मतत्त्वसाक्षात्कारः एव प्रकृते धर्मः इति शब्देन उच्यते। स एव प्रकृते धर्मः इति शब्देन उच्यते। तदेव अत्र उपस्कारग्रन्थे उक्तं, षण्णां पदार्थानां साधर्म्यवैधर्म्याभ्यां तत्त्वज्ञानमेव तत्त्वज्ञानमेव आत्मतत्त्वसाक्षात्कारप्राप्तये परमपन्था। षण्णां पदार्थानां साधर्म्यवैधर्म्य उभाभ्याम् एतदुभाभ्याम् तत्त्वज्ञानमेव, पदार्थानां तत्त्वज्ञानमेव आत्मनः तत्त्वसाक्षात्कारं प्रति हेतुः। एतादृश एवं रीत्या प्राप्तः यः आत्मतत्त्वसाक्षात्कारः स एव मुक्तिसाधनं भवति। तस्यैव तथाविध तत्त्वसाक्षात्कारस्यैव मुक्तिसाधनत्वरूपयोग्यता सम्पद्यते। तर्हि किं कर्तव्यं वेदोक्तम् इति चेत्, निवृत्तिलक्षणात् धर्मात् साधर्म्यवैधर्म्याभ्यां पदार्थानां तत्त्वज्ञानं भवति। तद्भवति चेत् आत्मनः तत्त्वसाक्षात्कारः अनायासेन लभ्यते। ततश्च अवश्यमेव मुक्तौ एव पर्यवस्यति इति मनसि निधाय ग्रन्थकारः भगवान् परमकारुणिकः कणादमहर्षिः प्रथमतः धर्मस्वरूपम् उक्त्वा ततः परं धर्मे प्रमाणं किम्, पुनः धर्मात् किं फलं भविष्यति इत्यपि उक्त्वा तत्र धर्मसाधनं पदार्थाः षट् भावपदार्थाः ये सन्ति तेषां पदार्थानां साधर्म्यवैधर्म्यादिकं निरूप्यते इति एवं रीत्या अस्य ग्रन्थस्य शैली अथवा नयनं वर्तते। तत्र प्रथमं सूत्रम् अथ अतः धर्मं व्याख्यायामः। धर्मः निवृत्तिलक्षणः धर्मः। तथाविध धर्मः कः? धर्मसाधनं किम्? तस्य स्वरूपं कथं वा अवगन्तव्यम् इति यत्सर्वमपि अस्मिन् सूत्रे उपदिश्यते इति प्रतिज्ञा। अथ इति शब्दस्य अर्थद्वयं शास्त्रे प्रसिद्धम्। एकम् अनन्तर्यम् इति अर्थः अपि मीमांसा सूत्रे, अथातो धर्मजिज्ञासा इति मीमांसा सूत्रे अथ शब्दस्य अनन्तर्यं वर्णितम्। एवमेव ब्रह्मसूत्रेपि अथातो ब्रह्मजिज्ञासा इत्यत्रापि अथ शब्दस्य अनन्तर्यं वर्णितम्। अथ लिङ्गानुशासनम् इत्यत्र अथ इति शब्दस्य अत्र माङ्गलिकार्थकत्वं वर्णितम् इति अथ शब्दस्य अर्थद्वयं प्रसिद्धम्। प्रकृते अथ शब्दस्य कः अर्थः इति चेत् तत्र व्याख्याकारैः उभयविध अर्थः अपि वक्तुं शक्यते। तत्र बाधकं किमपि नास्ति इति वर्ण्यते। एकदा न, एकदा
अतशब्दस्य अर्थद्वयमिति नोच्यते। भवद्भिः यः कोऽपि अर्थः स्वीक्रियतां तत्र प्रथमसूत्रस्य व्याख्यानम् अबाधितमेव सम्भवति इति व्याख्याकारैः तत्र प्रदर्श्यते। प्रथमतः आनन्तर्यरूप अर्थकत्वम् अतशब्दस्य उपपन्नं न वा इति चिन्तयामः। आनन्तर्यम् इत्युक्तौ कस्मादनन्तरं भवद्भिः उच्यते इति चेत् अत्रैव इदानीं वर्णितं विवेकिनः दुःखनिवृत्तिलक्षणरूप मोक्षसाधनं किम् आत्मतत्त्वसाक्षात्कार एव इति श्रुति स्मृति पुराण इतिहासैः विवेकिनः ज्ञातवन्तः। अयमेव उपायः अस्ति नान्यपन्था इति विवेकिनः ज्ञातवन्तः। परन्तु तद् आत्मतत्त्वसाक्षात्कार प्राप्तव्यश्चेत् कः उपायः इति तु ज्ञानं तु विवेकिनां नास्ति। अतः आत्मतत्त्वसाक्षात्कार उपयोगी मार्गः कः इति शिष्याणां प्रश्नः, विवेकिनां प्रश्नः आसीत्। एतत् प्रश्नः वा जिज्ञासा वा आसीत्। यत् जिज्ञासा निवृत्त्यर्थं कनादमुनिम् इमे विवेकिनः उपसेदुः। कनादमुनिनां सकाशे इयं जिज्ञासा तैः समर्पिता, विवेकिभिः समर्पिता अथवा प्रश्नः उत्थापितः। एतत् शिष्यप्रश्नानन्तरम् एतेषां विवेकिनां प्रश्नानन्तरम् इति अतशब्दस्य एवं व्याख्या कर्तुं शक्यते इति उपस्कार व्याख्या एवमस्ति। अथ इति शिष्य आकाङ्क्षानन्तर्यमाः इति तत्र उपस्कारपङ्क्तिः। शिष्याणां या आकाङ्क्षा जिज्ञासा प्रश्नः तादृशप्रश्नानन्तरं धर्मं व्याख्यास्यामः इति अन्वयः। अतः इति अस्ति। अतः नाम यस्मात् हेतोः इति अर्थः। इमे शिष्याः वस्तुतः एव पृच्छन्ति, सामान्यतः कालयापनार्थं न पृच्छन्ति। इमे च श्रवणादिपटवः। अस्माभिः एतत् प्रश्नस्य उत्तरं यदुच्यते तादृश उत्तरम् अनुसन्धाय इमे अवश्यं साधनशीलाः भविष्यन्ति इत्यस्मात् हेतोः इत्यर्थः। यतः श्रवणादिपटवः अनसूयकाः अन्तेवासिनः इमे सन्ति इति कृत्वा इमे मन्निकटे आगत्य पृष्टवन्तः इति कृत्वा अहं धर्मं व्याख्यास्यामि इति अत्र मुनीनाम् अभिप्रायः। अतः शिष्याणां श्रवणादिपाटवसम्पत्तिः वर्तते इत्यस्मात् हेतोः श्रवणमनननिदिध्यासन रूप साधन संपत्ति योग्यता अस्ति इत्यस्मात् हेतोः शिष्याणाम् अस्ति इत्यस्मात् हेतोः एतेषां प्रश्नानन्तरम् अहं धर्मं व्याख्यास्यामि इति अतशब्दस्य अर्थः। इति एकविधः अर्थः। द्वितीयः अर्थः अतशब्दस्य मङ्गलार्थकत्वम् इति भवतु। युज्यते, तदपि युज्यते एव। अतशब्दस्य मङ्गलार्थकत्वं कुत्र सिद्धमस्ति चेत् तत्र ओङ्कारस्य अतशब्दस्य द्वौ एतौ ब्रह्मणः पुरा कंठं भित्त्वा विनिर्यातौ तेन मांगलिकौ भौ
ओम इति शब्दः अथ शब्दः एतदुभयमपि पूर्वं ब्रह्मणः कण्ठं भित्त्वा इमौ शब्दौ द्वौ अपि विनिर्यातौ बहिः आगतौ। अतः ब्रह्मणः कण्ठात् इमौ शब्दौ आगतौ इति कृत्वा अस्य शब्दस्य एतयोः शब्दयोः माङ्गलिकत्वम् अस्ति। अतः ओंकारः अपि माङ्गलिकः, पुनः अर्थशब्दोऽपि माङ्गलिकः। इत्युक्ते माङ्गलिकः नाम शुभप्रदायकः इति अर्थः। तर्हि प्रकृते अथ इति ग्रन्थशब्द अथ इति शब्दः सूत्रघटकः यः विद्यते सः शुभप्रदायकः, माङ्गलिकः, मङ्गलरूपः। किं शुभं प्रददाति चेत् ग्रन्थस्य समाप्तिरूप शुभं प्रददाति अयम् अथ शब्दः। अतः अथ शब्दः मङ्गलरूपः जातः इति अन्यैः तत्र अत्रैव उपस्कारे एव अयमपि अर्थः वक्तुं शक्यते। अथ शब्दस्य माङ्गलिकत्वम् इत्यपि अर्थः वक्तुं शक्यते। सः अर्थः स्वीक्रियते अपि तत्र कोऽपि बाधः नास्ति इति एतैः प्रतिपाद्यते। अथ शब्दः मङ्गलार्थः तदुक्तम् ओङ्कारश्च अथ शब्दश्च द्वौ एतौ ब्रह्मणः पुरा कण्ठं भित्त्वा विनिर्यातौ तेन माङ्गलिकौ उभौ इति। अथ शब्दः मङ्गलार्थः इति स्वीकृत्य अथ इति पर्यन्तम् एकः भागः तत्र मङ्गलम् अनुष्ठितम् इति अभिप्रायः। अतः धर्मं व्याख्यास्यामः इत्येव प्रकृते तत्र वाक्यार्थसम्पादकः भवति। अतः इत्यस्य शिष्याणाम् एतादृश साधनसदुत्तयसम्पत्तियोग्यता, साधनसदुत्तयसम्पत्तिर्नाम एते अवश्यं धर्मस्वरूप ज्ञानेन एते अवश्यं तत्र साधनमार्गे भविष्यन्ति, श्रवणादिपटवः सन्ति इत्यस्मात् हेतोः तत्र धर्मविचारकरणे एतेषां योग्यता अस्ति। अतः धर्मस्वरूपम् इदानीं प्रकृते उपदिश्यते इति एवमपि सूत्रार्थः प्रकृते वर्णयितुं शक्यते इति द्वितीया व्याख्या। तथा च प्रथमं सूत्रम् अथ अतः धर्मं व्याख्यास्यामः। अस्मिन् सूत्रे चत्वारि पदानि सन्ति। इदं सूत्रं वैशेषिकमहर्षिणा प्रणीतं प्रथमं सूत्रमस्ति। एतादृश निवृत्तिलक्षणरूपधर्मः प्रकृते प्रतिपाद्यते इति प्रतिज्ञा कृता वर्तते। अग्रिमं सूत्रं कः अयं धर्मः, धर्मविचारः करणीयः इति उक्तम्। धर्मस्य स्वरूपं वर्ण्यते इति उक्तम्। कः सः धर्मः इति चेत् तत्र द्वितीयं सूत्रम् उक्तम् यतो अभ्युदय निःश्रेयस सिद्धिः सः धर्मः इति। यतः अभ्युदय निःश्रेयस सिद्धिः सः धर्मः इति द्वितीयं सूत्रम्। एतत् अग्रिम पाठे वयं चिन्तयामः। अत्र स्थापयामः। ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नमस्कारः।